ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यै गुरुपिण्यै नमः ओम नमः शिवाय ओम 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 श्री गुरुभ्यो नमः मोगिलचल्लवेणुगोपालदत्तात्रेय स्वामिने नमः ओम सामं जाम ऐं ओम राम दों त्रं घं ओम नमः शिवाय वेणुदत्तात्रेय नमो ओम ऐं द्रौ ब्रूं श्रीं वेणुदत्तलक्ष्मी देव्यै नमः ओम ह्रीं राम ह्रीं राम विष्णुशक्तये नमः ओम नमः शिवाय ओम श्रीमात्रे नमः ओम कमलाल श्रीमेरुचक्रमा नमः ओम श्रीमात्रे नमः ओम नमः शिवाय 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 श्री शिवसहस्रनाम स्तोत्रम पूर्वपीठिका वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिरा प्राञ्जलिप्राह विप्रर्षि नाम संग्रहमादितः उपमन्युर्वाच ब्रह्मप्रोक्तैः ऋषिप्रोक्तैः वेदवेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिः विहितैः सत्यैः सिद्धैः सर्वार्धसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वद्यं सर्वभूतहितं शुभं श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म प्रोक्तं सनातनं वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरजैनं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतिनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते कस्तस्य शक्नुयाद् वक्तुं गुणान् कार्ष्ण्येन माधव किन्तु देवस्य महतः संक्षिप्तार्धपदाक्षरं शक्तिसच्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यः स्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातः तुतो वै सतता मया अनादिनिधनस्याहं जगद्योनिर्महात्मनः नाम्ना किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेणस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यान्याः प्रपितामहः तानि निर्मध्य मनसां दद्नो घृतमिवोद्धृतं गिरेसारं यदा हेम पुष्पसारं यथा मधु घृताक्षारं यदा मण्डस्तथैतत्सारमुद्धृतं सर्वपापापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनादिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्त्याय दातव्यं श्रद्धदानास्तिकाय च नाश्रद्धधानरूपाय नास्तिकायाजिदात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्णनरकं याति सह पूर्वैः सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्
यं ज्ञात्वा अन्तकालेऽपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डे पुरा प्रापतेन तण्डे कृतोऽभवत् अर्गाच्छैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवं ब्रह्मणामपि प्रद्ब्रह्मपराणामपि यत्परं तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि शान्तो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवा ऋषीणामपि यस्कृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणं यतो लोका भवन्ते न भवन्ति यतः पुनः यतो लोका सम्भवन्ते न भवन्ते यतः पुनः सर्वभूतात्मभूतस्य हरस्यामि तेजसः अष्टोत्तरसहस्रं तो नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि इति श्रीशिवसहस्रनामस्तोत्रम् अद्य करिष्ये नमः। ध्यानं पूर्वपीठिकां ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं वञ्जवज्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दन्दक्षभाजे वहन्तं नागं पाशं च घण्टां प्रलयहुतवकं साङ्कुशं वामभाजे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। स्तोत्रम् ॐ स्थिरस्ताणुप्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटे चर्मे चर्मी च शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाष्टश्च सर्वभूतहरप्रभुः प्रवृत्त्यश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः दशानवासी भगवान् खचरो गोचरोऽर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगद्भिः पवित्रञ्च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूतादिरादिकरो निधिः सहस्राक्षो विशालाक्ष शोभो नक्षत्रसाधकः चन्द्रसूर्यशनिकेतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नगः आद्यन्तवयकर्ता च महातपां घोरतपां अदीनो दीनसाधकः संवत्सरकरो मन्त्रप्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहो स्वनिमिषो नीलकण्ठ उमापतिः विश्वरूप स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता दिग्वासाः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वीबाणहस्तकपालवान् अशनी शतग्नि खड्गी पट्टीसी चायुधि महान् श्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुभद्रश्च उदग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतेर्दः कृष्ण एव च मृगालरूपसिद्धार्दो मुण्डः सर्वशुभङ्करः
अजश्च बहुरूपश्च गन्धधारी कपद्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः ऋजटी चेरवासाश्च रुद्रस्येनापतिर्विभुः आगश्चरो नक्तं चरस्तिग्मामन्योः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचन्द्राचर्माम्बरावृतः आलयोगी महानादः सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापासो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अदर्शनो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापचाहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्धोजितोपवरः गम्भीरघोषो गम्भीरो गम्भीर बलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतेक्षणदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुवा पीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशनः सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धेः सर्वविग्रहयेव च शिखे मुंडे जटे ज्वाले मूर्तिजो मूर्धगो बलि वेणवी पणवी ताली खली कालकटङ्कः कालकटङ्कटः नक्षत्र विग्रह मतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभाग सर्वगोमुखः विमोचन सुसरणो विरण्यकवचोद्भवः नेत्रजो जलबलचारी च महीचारी श्रुतस्तदा अर्वतोर्यनिनादी च सर्वातोद्य परिग्रह जालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदश्रिकालत् दृक्कर्म सर्वबन्धविमोचनः बन्धनस्वसुरेन्द्राणां योधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववास सर्वचारी दुर्वासा वासवो मरः मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः रोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्पचेरनिवासनः मुख्यो अमुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदा सर्वतोमुखः आकाशनिर्विरूपश्च निपाती ह्यवशक्कः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो यश्वाश्वत्थोर्धकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपर्णो मृदुरव्ययः महासेनो विशाखश्च षष्टिभो भागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमो स्तम्भन एव च वृत्तावृत्तकरस्थालो मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी निपिनाकभृत् निमित्तस्थो निमित्तं च नन्दिकरो हरिः नन्दीश्वरस्य नन्दे च नन्दनो नन्दिवर्धनः भगहारी निहंता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिंगश्चारुलिंगस्तदैव च
लिंगाध्यक्ष सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहास संकल्पश्च गौतमोऽधनिशाकरः दम्भो हृदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता वसुपतिर्महाकर्ता शनौषधः अक्षरं परमं ब्रह्म बलवच्चक्र एव च नीतिर्ह्यनीतेः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसाद सुस्वप्नो दर्पणो धत्वमित्रजित्ते वेदकारो मंत्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिमुदूम्रो हुतो हविः पुरुषणः शङ्करो नित्यवच्चस्वी गोपचेतनः नीलस्तराङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिभावश्च भागीभागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोस्तश्च महाहनुः महानाथो महाकम्बुर्महाग्रीवः श्मशानभाक् महावट्टाः महारथको यन्तरात्मा मृगालयः लम्बनो लम्बितोस्थश्च महामायपयोनिधिः महादन्तो महादंश्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव जितश्च महामुनिः उच्चाकारो रुचगेतो रणलो वायुवाहनः कण्डली वीरुधामा च देवाधिपतिरेव च अधर्वशेषसामास्य वृक्षसहस्रामितेक्षणः यजोपादबुधो गुह्य प्रकाशो जङ्गमस्तदा अमोघादः प्रसादश्च अभिगम्यः सुदर्शनः उपकारप्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्तपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तदा लोको महात्मा सर्वपूजितः शुक्लः संपन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्तो विश्वकर्ममतिर्वरः विशालकस्ताम्रोस्तो अम्बुजालसुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो हदितिस्तार्क्ष्यः सुविज्ञेय सुशारदः परश्वदायुधो देवो यनुकारी सुबान्धवः कुम्भवेदो महाक्रोधः ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः अर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः सयज्ञारिः सकामारिर्महादंश्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेशो महादेवो विश्वदेवः सुरारिः अहर्बुज्ञो अनिलाभश्चेकितानो हविस्तदा अजैकपाच्छ कापाले त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धोमकेतो स्कन्धो वै श्रवणस्तदा ताता शक्रश्च विष्णुश्च मित्रस्त्वस्ता ध्रुवोदरः प्रभाव सर्वगो वायुरर्यमा सवितारविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्ण विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलो नलः बलवांश्चोपशान्तश्च पुराणपुण्यचिन्तुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्प च दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सतसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः
कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः सारग्रीवो महाजत्रो महाजत्रुरलोलश्च महामहौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनाद सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघ संयतो ह्यस्मो भोजन प्राणधारणः रुचिमान् मतिमान् दत्तः तत्कृतिश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो अप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानूचरश्चलः आवेदनीयादेशः सर्वगन्धसुखावगः तोरणसारणो वातः परिधीपतिकेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढस्य सुषाढश्च ध्रुवोदहरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणरक्षितः अष्टश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो असमाम्नायस्तेब्ददेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महान्नवनिपानवित् मूलं रत्नाङ्गो मूलं विशालो जमृतो व्यक्तस्तपोनिधिः आरोहणो अधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः योगकरो युगरूपो महारूपो महानागहनोपदः न्यायनिर्वपणः पादः पंडितो यचलोपमः बहुमालो महामालः शशीहरसुलोचनः विस्तारो लवणकूपश्रीयुगः सफलोदयः लोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गसुमुखः सर्वायुधसहः निवेदनसुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्तानः सर्वकारकर्मणां मन्दानो बहुलो वायुः सकल सर्वलोचनः स्थलस्थालकरस्थाली ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोक सर्वाश्रयक्रमः मुंडो विरूपो विकृतो दंडी कुंडे विकुर्वणः हर्यक्षकुबो वज्रे शतजिह्व सहस्रपात् सहस्रमूर्धा देवेन्द्र सर्वदेवमयो गुरुः सहस्रबाहु सर्वांगः शरण्य सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठ कृष्णपिङ्गलं ब्रह्मदंड विनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तेर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपो नैकात्म्ये नैकात्मा तिग्मजेता स्वयंभुवः उद्भगात्मा पशुपतेर्वान्तरं हो महाजनः चंदनी पद्मनालाग्रह सौरभ्युत्तरणो नरः कन्निकार महास्रग्भि नीलमौळि पिनाकदृत् उमापतिरुमाकान्तो जाह्नवी दृदुमादवः वरो वराघो वरदो वरेण्यः सुमहास्वनः महाप्रसादोदमन शत्रुः श्वेतपिङ्गलः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्प्रीतात्मा सर्वपार्श्वमुखस्रक्ष्यो धर्मसाधरणोपरः चराचरात्मा सूक्ष्मात्मा मृतो गो वृषेश्वरः आद्यर्षेर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेप्तो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षसंख्या समापनः
कला काष्ठा लवा मात्रा का मुहूर्ता वा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तो निर्गमः सदसद्वक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविस्तपं निर्वाणं साधनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षि देवासुरवरप्रदः देवासुरे देवादिदेवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवातात्मात्मसमात्मा सम्भवः ऋग्वेत्रिविक्रमो वैद्यो विरजो धीरजो अमरः रेड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्रे प्रासानां प्रभवो जयः गुहः कान्तो निजसर्गः पवित्रं सर्वपावनः पुण्ये शृङ्गप्रियो बभ्रो राजराजो निरामयः अभिरामसुरगणो विराम सर्वसाधनः ललाटाक्षो विश्वदेहो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नीवेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो चिन्त्य सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् श्रीशिवसहस्रनाम स्तोत्रम् उत्तरपीठिकाद्यगरिष्ये नमः फलश्रुतिः यदा प्रधानं भगवानिति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्तेन नर्षयः श्रोतव्यमच्चं वन्द्यं च कः च स्तोष्यति जगत्पतिं पश्चात्येवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः शिवमेभिस्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तशुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद् परमं ब्रह्माधिगच्छति ऋषस्यश्चैव ये देवाश्च स्तुवन्त्येतेन तत्परं ऊयमानो महादेवस्तुष्यते नेतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्या प्रधानतः आस्तिकाः श्रद्धानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानं परं देवं सनातनं कर्मणा मनसा वाचा भावेनामिततेजसः शयाना जाग्रमाणश्च व्रजन्नुपविशं सदा उन्मिषं निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवं स्तुवन्तः स्तूयमानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वधा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निश्चला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगता प्रपद्यन्ते महेश्वरं प्रपन्नवत्सलो देवः संसारात् समुद्धरेत् मन्ये विकुर्वन्ति देव संसारमोचनं मनुष्याणां मृते देवं नान्या शक्तिसौस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णातङ्गिना शुभबुद्धिना सौमेतं भगवतो ब्रह्मा स्वयमवधारयत् ब्रह्मा स्वयमवधारयत् ईयते च सबुद्ध्येत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं
योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ते एकभक्त्यातु शङ्करं या गतिः साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितं ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युप्रोवाच रुद्रेभ्यः सण्डिमागमत् महता तपसा प्राप्त सण्डिना ब्रह्मसद्मनि सण्डिप्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणासाध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवानाह वैवस्वतो यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोभ्यर्भाषत मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्यहमित्रघ्नं स्तवं दद्यां च विश्रुतं स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संहितं हास्यं वेघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचाया तु धाना वा भुजगा भुजगा अपि यः पठेत शुचिप्रार्थ ब्रह्मचारी जितेन्द्रियः भूत्वा अभग्नयो ब्रह्मचारी जितेन्द्रियः भूत्वा अभग्नयो वर्षन्तो सोऽश्वमेधफलं लभेत् इति श्रीमहाभारते अनुशासनि पर्वणि महादेवसहस्रनामस्तोत्रं नाम सप्तदशोऽध्यायः समाप्तः। ॐ नमः शिवाय। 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 ॐ श्रीमात्रे नमः। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। स्वस्ति।